आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा। भावना भगिनी। आचार्याः पितर्पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा सम्बन्धिनस्तथा। सम्बन्धिनस्तथा नस्तथा। शालाः सम्बन्धिनस्तथा। भगिनी, that na is full. सम्बन्धिनस्तथा। शालाः सम्बन्धिनस्तथा. And in the first line, पितरः पुत्राः. पितरः पुत्राः. आम् महोदय. आम्, उत्तमं. तेजल भगिनी. आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा. उत्तमं. भूमि पटेल भगिनी. आचार्या पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा. भगिनी, सम्बन्धि. सम्बन्धि. आम्, उत्तमम्. एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु महीकृते. मोहना भगिनी. एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अभित्रैलोक्यराज्यस्य हेतोः किं नु महीकृते. अपि त्रैलोक्य. अपि ना. once again can I tell? भगिनी, सेकंड लाइन மட்டும் திருப்பி சொல்லுங்க. अपि त्रैलोक्यराज्यस्य हेतो त्रैलोक्य. त्रैलोक्य त्रैलोक्य. अपि त्रैलोक्यराज्यस्य. करेक्ट. இப்போ நம்ம ஹேதோ கிம் தான சொல்றோம், கிம் சொல்லல. அதே மாதிரி தான் த்ரைலோக்ய. त्रैलोक्य. क वन भगिनी. क नो त्रैलोक्य. बहु समीचीनम्. अपि त्रैलोक्य राज्यस्य हेतोः किं नु महीकृते. उत्तमम्. अलका भगिनी. आम्. एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराजस्य हेतोः किं नु महीकृते. भगिनी, can you recite it again? Yeah. एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन घ्नतोऽपि. भगिनी, that p is hrasva. घ्नतोऽपि.
ज्ञतोऽपि ह्रस्व अस्ति ओके ह्रस्वम् एतान् हन्तुमिच्छामि ज्ञतोऽपि मधुसूदन it is not घ्नतोऽपि madhu, it is घ्नतोऽपि madhusudana. ज्ञतोऽपि मधुसूदन Just सम्यक् practice bagini. It is coming as dirgham, it's okay, just practice. Daksa bagini. एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः. विनोद महोदय. निहत्य धार्तराष्ट्रान्नः का प्रीतिः सज्जनार्दन पापमेवाश्रयेदस्मान् हन्त्वैतानाततायिनः का प्रीतिः स्याज्जनार्दन. का प्रीतिश्च जनार्दन स्याज्जनार्दन. महोदय, it is not स्याज्जनार्दन, it is स्याज्जनार्दन. का प्रीतिश्च जनार्दन. उत्तमम्. NKKK भगिनी. निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः. पापमेवाश्रयेदस्मान्. ओके पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः. Now correct? आशा भगिनी. एकनिमिष. निहत्य धार्तराष्ट्रान् का प्रीतिः स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः. ततायिनः. हत्वैतानाततायिनः. इनः, it is ततायिनः. हत्वैतानाततायिनः. धार्तराष्ट्रान्नः in the first line. निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्याज्जनार्दन पापमेवाश्रये तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव. प्रतिभा भगिनी. तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव. उत्तमं. कुशी पटेल. तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान्
स्वजनं हि कथं हत्वा सुखिनः स्याम माधव। उत्तमं लक्ष्मी भगिनी। तस्मान्नार्गवयं हन्तुं दार्धराष्ट्रान् स्वबान्धवान् स्वजनं कियदं हत्वा सुखिनः श्याम माधव। भगिनी स्वजनं हि कथं हत्वा। स्वजनं हि कथं हत्वा सुखिनः श्याम माधव। सुखिनः स्याम। सुखिनः श्याम माधव। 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 आम् उत्तमं। देविका भगिनी। तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः श्याम माधव। भगिनी कथं हत्वा। कथं हत्वा। कथं हत्वा। अपर स्याम सुखिनः स्याम। सुखिनः श्याम। सुखिनः श्याम। आम् उत्तमं। भूमि पटेल भगिनी। तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव। उत्तमं। दक्षा भगिनी। दक्षा भगिनी। तस्मान्नार्हा वयं हन्तु धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव। भगिनी तस्मान्नार्हा। तस्मान्नार्हा। आम् उत्तमं। जस्ट प्रैक्टिस द हार्ड कॉन्सोनेंट्स भगिनी। अस्तु। यस ओके। यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम्। सिद्धांत कपूर महोदय। यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम्। उत्तमं। अलका भगिनी। यद्यप्येते। यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम्। सम्यक्। अश्विनी धूमाले भगिनी। यद्यपेतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम्। सम्यक्। कृतिका भगिनी। धन्यवाद। यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम्। कथं न ज्ञेयमस्माभिः
पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन। माधुरी भगिनी। कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन। सुनीता भगिनी। कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन। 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 भगिनी ज्ञेयमस्माभिः in first line. Okay, I'll say it again. Katham na ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलम्। महोदय। विनोद महोदय। कथं न ज्ञेयमस्माभिः पापादास्मिन्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन। ज्ञेयमस्माभिः। ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं। पापादस्मान्निवर्तितुं। उत्तमं। धन्यवाद। खुशी पटेल। खुशी पटेल। अस्तु। भूमि पटेल भगिनी। कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन। बहु समीचीनं। कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत। मंगल भगिनी। कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत। सॉरी, अधर्मोऽभिभवत्युत। आम्, उत्तमं। तेजल भगिनी। कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत। उत्तमं। प्रीति भगिनी। कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत।
सम्यक् भगिनि। अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः। लक्ष्मी भगिनी। अधर्माभिभवात् कृष्ण प्रतुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेयः जायते वर्णसङ्करः। स्त्रीषु दुष्टासु वार्ष्णेय। स्त्रीषु दुष्टासु वार्ष्णेय। दुष्टासु दुष्टासु अशु इल्ल भगिनि स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः। उत्तमं। मोहना भगिनी। अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः। उत्तमं। देविका भगिनी। अधर्माभिभवात् कृष्ण प्रदिश्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः। उत्तमं। महेश महोदय। अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः। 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 सङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः। दक्षा भगिनी। संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः। उत्तमं। प्रतिभा भगिनी। संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः। उत्तमं। सुनीता लालवनी भगिनी। संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः। उत्तमं। आशा भगिनी। आशा भगिनी। संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः। उमा पाटिल भगिनी। दोषैरेतैकुलघ्नानां वर्णसङ्करकारकैः उत्सादयन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। उत्साद्यन्ते। उत्सादन्ते। आम्। उत्तमं। तेजल भगिनी। धन्यवाद। दोषैरेतैः
कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। सिद्धांत कपूर महोदय। दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। उत्तमं। मंगल भगिनी। आम् दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। उत्तमं। भूमि पटेल भगिनी। उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुमा। भवतीत्यनु। उत्तमं। माधुरी भगिनी। उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुमा। उत्तमं। तेजल भगिनी। उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुम। उत्तमं। लक्ष्मी भगिनी। अहो बद महत् पापं कर्तुं विवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः। उत्तमं। प्रीति भगिनी। अहो बत महत पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः। भगिनी। महत् पापं। महत् पापम्। उत्तमं। मोहना भगिनी। अहो महत् पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः। उत्तमं। विनोद महोदय। यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत्। उत्तमं। देविका भगिनी। युधि मामप्रतीकारम् असस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत्। भगिनी। अशस्त्रं शस्त्रपाणयः। अशस्त्रं शस्त्रपाणयः। आम्। उत्तमं। सिद्धांत। संजय उवाच एवमुक्त्वार्जुनः संख्ये रथोपस्थ उपाविशत् विसृज्य शशरं चापं
शोकसंविघ्नमानसः। उत्तमम्। अलकावद्वाना भगिनी। सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य संशरं चापं शोकसंविघ्नमानसः। विसृज्य सशरम्। सशरम्। आम्, उत्तमम्। सुनीता भगिनी। संजय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसर्ज्य सशरं चापं शोकसंविघ्नमानसः। विसृज्य सशरम्। विसृज्य सशरम्। आम्, उत्तमम्। लक्ष्मी भगिनी। लक्ष्मी भगिनी। ओके। सञ्जय उवाच एवमुक्त्वार्जुनसङ्गे रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः। भगिनी, सङ्ख्ये। सङ्ख्ये। अपर सेकेंड लाइन विसृज्य सशरं चापं। विसृज्य सशरं चापं सशरं चापं। सशरं चापं चापं। चापं। आम्। विसृज्य सशरं चापं शोकसंविघ्नमानसः। सम्यक्। आम्, सम्यक्। तेजल भगिनी। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषादयोगो नाम प्रथमोऽध्यायः। अस्तु। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन। One request from all of you, please practice the Visargam rules and the Mahapranas. Okay. धन्यवादः सर्वेभ्यः। राम राम राम।